राघवीन्द्रार्य श्रीराघवेन्द्रार्य श्रीराघवेन्द्रार्य पाहि प्रभो श्रीराघवेन्द्रार्य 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 मां रक्ष भो नाशाय विज्ञानपूर्णाय सुज्ञानदात्रे नमस्ते गुरो आनन्दरूपाय नन्दात्मज श्रीपदाम्भोजभाजे नमस्ते गुरु गुरो नेन कष्टप्रहाणेन शिष्टस्तुत श्रीपदम्बोजभूडे भवत्पादपाथो जमाध्याय भूयोऽपि भूयो द्वयात्पाहि भू पिशाचादिकन्द्रावयित्वाशु सौख्यम् जनानाम् परोषिश भो ऊजकृपापूरपाथो निदेमंक्षु तुष्टोऽनुगृह्णासि भक्तान् विभो

यशस्ते विभाति प्रकृष्टं प्रपन्नार्ति हन्तर्महोदारभो क्लिप्तातिभक्तौ गकाम्यार्तदातर्भवाम्भोदि पारङ्गतप्राज्ञ भो एकान्तभक्ताय माकान्तपादाब्ज उच्छाय लोके नमस्ते विभो ऐश्वर्य भूमन् ऐश्वर्यभूमन्महाभाग्यदायिन् परेषाञ्च कृत्यादिनाशिन् प्रभो ॐकारवाच्यार्थभावेन भावेन भावे लब्धोदयश्रीकयोगेश भो और्वानलप्रख्यदुर्वादिदावानलै सर्वतन्त्रस्वतन्त्रेश भो सम्भूतमुख्यामराराध्य भूनाथ भक्तेश भावज्ञ भोराय अस्तङ्गतानेकमायादिवादेश विद्योतिताशेष वेदान्तभो राशेषलोकाय सेवानुसक्ताय भू हद्योतसारेषु प्रत्यर्तिसार्थेषु मध्यन्नमार्ताण्डबिम्बा भू विष्टगर्वाम्बुशोषार्यमात्युग्रनं ब्राम्बुदेव्यामिनीनाथपो भो रामयद्वान्तविद्वंसनोद्धाम दे दीप्यमानार्कबिम्बा भवो कौपीन वस्त्राङ्ककूपीन पीनाङ्कहंसाङ्क भो शकाण्डेश पाखण्ड वाक्काण्डतामिश्रमार्ताण्डपाषण्ड भूमाणुभागं न विद्मस्त्वदन्तः सुसद्मैव पद्माधवस्यासि भू जाढ्यं हि नस्ति च्वराश क्षयाद्याशुते पादपद्माम्बुलेशोऽपि भो जष त्वजीयैश्वलब्ध्यो रुचेतः समारूढमारूढपक्षोऽङ्गभो चिकप्राप्ततुष्टाय सद्यप्रपन्नोऽसि भो ईकारहस्यार्थविज्ञापनग्रन्थविस्तारलोकोपकर्तः प्रभो

पत्रय विभूतस्य भक्तस्य तापत्रयम् हंसि भो आनत्रय प्रापकज्ञानदातस्त्रिधामाङ्घ्रिभक्तिम् प्रयच्च प्रभो दारिद्र्ययोगेन योगेन सम्पन्न सम्पत्तिमादेहि भो धावन्ति ते नामधेयाभिसङ्कीर्त्यनेन सामाशु वृन्दानि भो जन्मादि गतः साध्वसं संहरोदारभो माता त्वमेवेति माता त्वमेवेति मित्रं त्वमेवेत्यहं वेद्वि वर्णावळी वर्णावळीकार्यलोपेऽपि भक्तस्य शक्तोऽसि भो ोऽस्मि संसारपाशेन तेङ्घ्रिं विना न्यागतिर्नित्यमेमि प्रभो भवे भजामि हवाचा वदामि त्वदीयम् पदम् दण्डवत् स्वामि भो शुमान्योऽसि मत्या च धृत्या च मामद्यमान्यं कुरुद्रग् विभो कामये तन्न चापं ततस्त्वं शरण्यो भवत्येमि भो राजादिवश्यादिकुक्षिम्भरानेकचातुर्यविद्यासु मूढोऽस्मि भो ेषु थे भक्तवर्गेषु पूर्वेकलक्ष्यं कृपाङ्गलेशस्य माम् वाराङ्गनाद्यूतचौर्यान्यदारतत्वाद्यवद्यत्वतो मां प्रभो श्री न तवस्तो तव स्तोतुमाध्यातुमी दृग्वाहं करोमि शकिं भो वैरिवर्गं ममारा निरातुर्वमन्दो हरिराङ्घ्रिरागोऽस्तु भो सन्मार्ग सच्चास्त्रसत्सङ्गसद्भक्तिसुज्ञानसम्पत्तिमादेहि भो त्यास्पदोऽहं समानेष्वकीर्त्यावाङ्घ्रिम् प्रपन्नोऽस्मि संरक्ष भो लक्ष्मीविहीनत्वहेतोस्वकीयै सुदूरीकृतोऽस्मित्य वाचोऽस्मि भो करस्त्वम्भवाम्भोदिमज्जनानामिति त्वां प्रपन्नोऽस्मि भो कृष्णावदूतेन गीतेन मात्रक्षराद्येन गातास्तभेनेड्य आर्य श्री श्री श्रीराघवेन्द्रार्य श्रीराघवेन्द्रार्य पाय प्रभु